मंत्र खत्म होने से पहले आपका शत्रु अस्पताल पहुंच जाएगा, क्योंकि भगवान सूर्य जो समस्त ब्रह्मांड के ऊर्जा स्रोत हैं, उनकी कृपा से हर बाधा दूर हो सकती है। शास्त्रों में बताया गया है कि सूर्य के विशेष मंत्रों के जाप से नकारात्मक शक्तियां खत्म हो जाती हैं और शत्रु का अहंकार चकनाचूर हो जाता है। भक्तों, अगर आपका शत्रु आपको परेशान कर रहा है, बार बार आपका नुकसान कर रहा है, यहाँ तक कि वो दुष्ट शत्रु आपको बर्बाद करने और प्राण लेने की इच्छा रखता है, आप उससे मुक्ति पाना चाहते हैं, लेकिन दिनों तीन उसका आतंक बढ़ता ही जा रहा है, तो आज मैं आपको ऐसा सूर्य चमत्कारी मंत्र बताने जा रहा हूं जिससे आपका शत्रु तड़प उठेगा और खुद ही आपकी राह से हट जाएगा। सूर्य देव के इस मंत्र के प्रयोग से शत्रु मानसिक और शारीरिक रूप से कमजोर होने लगता है। अगर वह आपके विरुद्ध कोई षड्यंत्र कर रहा होगा तो वो खुद उसमें फंस जाएगा। लेकिन ध्यान रहे, इस मंत्र का उपयोग केवल सही उद्देश्य से करें, क्योंकि यह बहुत ही प्रभावशाली और अत्यंत चमत्कारी मंत्र है। भक्तों, शास्त्रों के अनुसार जो भी व्यक्ति इस मंत्र का 11 से 108 दिन तक नित्य दिन एक माला जाप करते हैं या समय के अभाव में मंत्र उच्चारण पाठ को श्रवण करते हैं, उनके जीवन से शत्रु समेत सभी प्रकार की बाधाएं स्वतः समाप्त होकर सभी मनोकामनाओं की पूर्ति शीघ्र होती है। आप चिंता मुक्त होकर सही कर्म करते रहें और जब भी मौका मिले सूर्य देव का ध्यान करते हुए जीवन भर सभी प्रकार के शत्रु जैसे रोग, शोक, भूत, प्रेत, टोना टोटका के बुरे प्रभावों से मुक्त रखने और सभी मनोकामनाओं को पूर्ण करने की विनती सूर्य देव से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। अगर आपको लिखने आता है तो कमेंट बॉक्स में ओम सूर्याय नमः लिखकर अपनी अर्जी जरूर लगाएं। जो शत्रु आपको दुख तकलीफ देकर अस्पताल भेजना चाहता है, सूर्य देव के इस चमत्कारी मंत्र के प्रभाव से वो शत्रु खुद अस्पताल पहुंच जाएगा। भक्तों, सच्ची श्रद्धा भाव से श्रवण करें, अपनी अर्जी सूर्य देव के समक्ष पेश करें, आपकी हर इच्छा पूरी होने लगेगी। भक्तों, ॐ हरां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ हरां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ हरां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ हरां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ हरां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् ईडा च दुःसमाराजन् जायते सततं नृणाम्। ईडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को खुशहाल बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए सूर्य देव पर भरोसा रखें और जब भी मौका मिले चिंता से मुक्त होकर इस मंत्र उच्चारण पाठ को पूरा जरूर सुनें। आपकी सभी मनोकामनाओं की पूर्ति शीघ्र होगी भक्तों।